अथ चतुर्थः सर्गः। ह्रियमाणौ तु काकुत्स्थौ दृष्ट्वा सीता रघूत्तमौ उच्चैश्वरेण चुक्रोश प्रगृह्य सुमहाभुजौ। एष दाशरथी रामः सत्यवाञ्छीलवाञ्छुचिः रक्षसा रौद्ररूपेण ह्रियते सह लक्ष्मणः। माम् रक्षा भक्षयिष्यन्ति शार्दूलद्वीपिनस्तथा माम् हरोत्सृज काकुत्स्थौ नमस्ते राक्षसोत्तमा। तस्यास्तद्वचनम् श्रुत्वा वैदेह्या रामलक्ष्मणौ वेगम् प्रचक्रतुर्वीरौ वधे तस्य दुरात्मनः। तस्य रौद्रस्य सौमित्रिः सव्यम् बाहुम् बभञ्जः रामस्तु दक्षिणम् बाहुम् तरसा तस्य रक्षसः। स भग्नबाहुः संविघ्नः पपाताशु विमूर्च्छितः धरण्याम् मेघसङ्काशो वज्रभिन्न इवाचलः। मुष्टिभिर्बाहुभिः पद्भिः सूदयन्तौ तु राक्षसम् उद्यम्योद्यम्य चाप्येनम् स्थण्डिले निष्पिपेशतुः। स विद्धो बहुभिर्बाणैः खड्गाभ्याम् च परीक्षतः निष्पिष्टो बहुधा भूमौ नममारस राक्षसः। तम् प्रेक्ष्य रामः सुभृशमवध्यमचलोपमम् भयेष्वभयदः श्रीमानिदम् वचनमब्रवीत्। तपसा पुरुषव्याघ्रराक्षसोऽयम् न शक्यते शस्त्रेण युधि निर्जेतुम् राक्षसम् निखनावहे। कुञ्जरस्येव रौद्रस्य राक्षसस्यास्य लक्ष्मण वनेऽस्मिन् सुमहच्छ्वभ्रम् खन्यताम् रौद्रवर्चसः। इत्युक्त्वा लक्ष्मणम् रामः प्रदरः खन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान्। तच्छ्रुत्वा राघवेणोक्तम् राक्षसः प्रश्रितम् वचः इदम् प्रोवाच काकुत्स्थम् विराधः पुरुषर्षभम्। हतोऽहम् पुरुषव्याघ्रशक्रतुल्यबलेन वै मया तु पूर्वम् त्वम् मोहान्न ज्ञातः पुरुषर्षभ। कौसल्या सुप्रजास्तात रामस्त्वम् विदितो मया वैदेही च महाभागा लक्ष्मणश्च महायशाः। अभिशापादहम् घोराम् प्रविष्टो राक्षसीम् तनुम् तुम्बुरुर्नाम गन्धर्वः शप्तो वैश्रवणेन हि प्रसाद्यमानश्च मया सोऽब्रवीन्माम् महायशाः। यदा दाशरथी रामस्त्वाम् वधिष्यति संयुगे तदा प्रकृतिमापन्नो भवान् स्वर्गम् गमिष्यति। अनुपस्थीयमानो माम् सक्रुद्धो व्याजहारः इति वैश्रवणो राजा रम्भासक्तमुवाचः। तव प्रसादान्मुक्तोऽहमभिशापात् सुदारुणात् भुवनम् स्वम् गमिष्यामि स्वस्ति वोऽस्तु परन्तप। इतो वसति धर्मात्मा शरभङ्गः प्रतापवान् अध्यर्धयोजनेतातमहर्षिः सूर्यसन्निभः। तम् क्षिप्रमभिगच्छत्वम् सते श्रेयोऽभिधास्यति। अवटे चापि माम् राम निक्षिप्य कुशलीव्रज। रक्षसाम् गतसत्त्वानामेष धर्मः सनातनः अवटे ये निधीयन्ते तेषाम् लोकाः सनातनाः। एवमुक्त्वा तु काकुत्स्थम् विराधः शरपीडितः बभूव स्वर्गसम्प्राप्तोऽन्यस्तदेहो महाबलः। तच्छ्रुत्वा राघवो वाक्यम् लक्ष्मणम् व्यादिदेशः कुञ्जरस्येव रौद्रस्य राक्षसस्यास्य लक्ष्मण वनेऽस्मिन् सुमहाञ्छ्वभ्रः खन्यताम् रौद्रकर्मणः। इत्युक्त्वा लक्ष्मणम् रामः प्रदरः खन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान्। ततः खनित्रमादाय लक्ष्मणश्वभ्रमुत्तमम् अखनत्पार्श्वतस्तस्य विराधस्य महात्मनः। तम् मुक्तकण्ठमुत्क्षिप्य शङ्कुकर्णम् महास्वनम् विराधम् प्राक्षिपच्छ्वभ्रेण दन्तम् भैरवस्वनम्। तमाहवे दारुणमाशु विक्रमौ स्थिराबुभौ संयति रामलक्ष्मणौ
मुदान्वितौ चिक्षिपतुर्भयावहम् नदन्तमुत्क्षिप्य बलेन राक्षसम् अवध्यताम् प्रेक्ष्य महासुरस्य तौषितेन शस्त्रेण तदा नरर्षभौ समर्थ्य चात्यर्थविशारदावभूबिले विराधस्य वधम् प्रचक्रतुः स्वयम् विराधेन हि मृत्युमात्मनः प्रसह्य रामेण यथार्थमीप्सितः निवेदितः काननचारिणा स्वयम् न मे वधः शस्त्रकृतो भवेदिति तदेव रामेण निशम्य भाषितम् कृता मतिस्तस्य बिलप्रवेशने बिलम् च तेनातिबलेन रक्षसा प्रवेश्यमानेन वनम् विनादितम् प्रहृष्टरूपाविव रामलक्ष्मणौ विराधमुर्व्याम् प्रदरे निपात्यतम् ननन्दतुर्वीतभयौ महावने शिलाभिरन्तर्दधतुश्च राक्षसम् ततस्तुतौ काञ्चन चित्रकार्मुकौ निहत्य रक्षः परिगृह्य मैथिलीम् विजह्रतुस्तौ मुदितौ महावने दिवि स्थितौ चन्द्रदिवाकराविव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 4थः सर्गः।